नमः। ओम नमो अरहते भगवते श्रीमते पास्थितंग्राय प्रवेशताय शुक्ल ध्यान पवित्र सर्वज्ञ सम्य सिद्धा उद्धाय परमात्मने परम सुखाय त्रिलोकमहि व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्या त्रिलोक संग्रह सत्य ज्ञान सत्य ब्रह्मणे ध्यानानंद फड़ामन मनता है इसी यार का श्राव श्राप का प्रमुख संकल्प नाशनाय घाति कर्म नाशनाय अघाति कर्म नाशनाय अपवादम चिंचिन मृत्युम अतिकामं दंभवं वैरं च सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वाग्निभयं सर्वदेशमारं तपतनरणसमानन्दं सर्वलोकानन्दनं सर्वदेशानन्दनं सर्वयजमानन्दनं सर्वं दुःखानन्दयते पच पच कीटं कीटं शीघ्रं शीघ्रं यदि सुखं त्रिशूलेके सुव्याधिविसनवर्जितम् अभयं क्षेममारोग्यं सुस्थिरस्तु विधीति शिवमस्तु। कुलघात धन धन धन्यम चंद्र प्रभवान पूज मलिनाथ वर्धमान पुरुषोत्तम शीतलनाथ पुण्य सुपदना नेमिनाथ पासनाथ देव नमः। श्री शांतेस्तु श्यामस्तु जयोस्तु नित्यमारोग्यमस्तु सर्वेषां पुष्ट्यस्तु तुष्ट्यस्तु समृद्धिस्तु कल्याणमस्तु सुखमस्तु। समस्त संस्थान वेदना परिवार समस्त ज्ञानदान गुरुकुल परिवार से संतोष कुमार जी जैन के आंखों के उपचार हेतु सफल उपचार हेतु शांति धारा शांति धारा शांति धारा अच्छे जयंती धन सा परिवार से स्वस्थ लाभ हेतु शांति धारा शांति धारा शांति धारा शुभम जी रविकांत जी अभिषेक जी सविता जी एवं ज्ञानधर्म गुरुकुल के सभी बच्चे के सफल हेतु शांति धारा शांति धारा शांति धारा समस्त संस्थान अवदान परिवार से समस्त ज्ञानदान गुरुकुल परिवार से व्याधिम निरंतो व्याधिम निरंतो व्याधिम निरंतो सर्व शांति गुरु गुरु तुष्टिम गुरु गुरु पुष्टिम गुरु गुरु स्वाहा स्वाहा स्वाहा। शांति से रोगत जिनेश्वर शशिनानाम शांति निरंतर तपो विभावितानाम शांति कसाय जय जम्बदेवे विमानाम शांति स्वभाव महिमानमुपागतानाम संपूजिकानाम प्रतिपालकानाम यतेन्द्र सामान्य तपोधनानाम देशैष्ठिराष्ट्रेश परसुराज्ञा करोतु शांति भगवजिनेन्द्रं करोतु शांति भगवजिनेन्द्रं करोतु शांति भगवजिनेन्द्रं करोतु शांति भगवजिनेन्द्रं।